ॐ ऋषि उवाच। शक्रादयः सुरगणा निहतेति वीर्ये तस्मिन् दुरात्मनि सुरारिबले च देव्या। तान् तुष्टभुः प्रणति नाम्र शिरोधरांसा वाग्भिः प्रहर्ष पुलकोद्गम चारुदेहा। देव्या यया तत्मिदं जगदात्मशक्त्या निःशेष देवगण शक्तिसमूहमूर्त्या। तामाम्बिकामखिल देवी महर्षि पूज्यं भक्त्या नतास्म विदधातु शुभानिशानः। यस्या प्रभावमतुलं भगवान् अनन्तो ब्रह्म हरस्य नहि वक्तुमलं बलं च। सा चण्डिकाखिल जगत् परिपालनाय नाशाय चाशुभवयस्य मतिं करोतु। या श्री स्वयं सुकृतीनां भवनेखो लक्ष्मी पापात्मनां कृतधियां हृदयेषु बुद्धि। श्रद्धा सतां कुलजना प्रभवस्य लज्जा तां त्वं नतास्म परिपालय देवि विश्वं। किं वर्णयाम तव रूपमचिन्त्यमेतत् किं चातिवीर्यमसुरक्षयकारि भूरि। किं चाहवे सुचरितानि तवाद्भुतानि सर्वेषु देवसुरदेवगणादिकेषु। हेतु समस्त जगतां त्रिगुणापि दोषैर्न ज्ञायसे हरिहरादिभिरप्यपारा। सर्वाश्रयाखिलमिदं जगदंशभूत अमव्याकृता हि परमा प्रकृतिस्थमाद्या। यस्या समस्त सुरता समुदीर्णेन तृप्तिं प्रयाति सकलेखुमखेषु देवी। स्वाहा शिवै प्रीतिगणश्च तृप्तिहेतु रुचार्यसे त्वमत एव जने स्वधा च। या मुक्तिहेतुरविचिन्त्य महाव्रता त्वमभ्यस्य से सुनियतेन्द्रियतत्त्वसारे। मोक्षार्थिभिर्मुनिभिरस्त समस्तदोषैर्विद्यासि सा भगवती परमा हि देवी। शब्दात्मिका सुविमलार्घयुखाङ्निधान मुद्गीतरम्य पदपाठवतां च साम्नां। देवी त्रयी भगवती भवभावनाय वार्ता च सर्वजगतां परमातृहन्त्री। मेधासि देवी विदिताखिलशास्त्रसारा दुर्गासि दुर्गभवसागर नरसङ्गा। श्रीकैटभारहृदयैककृताधिवासा गौरी त्वमेव शशिमौलिकृतप्रतिष्ठा। इक्षत्सहासममलं परिपूर्णचन्द्र बिम्बानुकारि कनकोत्तम कान्तिकान्तम्। अत्यद्भुतं प्रहितमातरुखा तथापि वक्त्रं विलोक्य सहसा महिषासुरेण। दृष्ट्वा तु देवी कुपितं भ्रुकुटीकराल मुद्यक्ष शङ्खसदृशछवियन्य सद्यः। प्राणान् मुमोच महिखास्तदतीव चित्रं कैर्जीव्यते हि कुपितान्तकदर्शनेन। देवी प्रसीद परमा भवती भवाय सद्यो विनाशयसि कोपवती कुलानि। विज्ञातमेतदधुनैव यदस्तमेतत् नित्यं बलं सुविपुलं महिषासुरस्य। ते सम्मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः। धान्यास्त एव नृभितात्मज भृत्यदारा येखं सदाभ्युदयदा भवति प्रसन्ना। धर्मयानि देवि सकलानि सदैव कर्म नत्यादृतः प्रतिदिनं सुकृती करोतु। स्वर्ग प्रयाति च ततो भवति प्रसादा लोकत्रयेऽपि फलदाननुदेवि तेन। दुर्गे स्मृता हरसि भीतिमशेख जन्तो स्वस्थे स्मृता मतिमतीव शुभं ददांसि। दारिद्र्यदुःखभयहारिणि का त्वदन्या सर्वोपकारकरणाय सदार्धचित्ता। एभिर्हतैर्जगदुपैत सुखं तथैते कुर्वन्तु नाम नरकाय चिराय पापं। सङ्ग्राममृत्युमधिगम्य दिवं प्रयान्तु मत्वेति नूनमहितान् विनिहंसि देवी। दृष्ट्वैव किं न भवती प्रकरोति भस्म सर्वासुरान् रिकुयात् प्रहिणोखि शस्त्रं। लोकान् प्रयान्त रिपवोऽपि शास्त्रपूता इत्थं मतिर्भवति ते क्वपि ते साध्वी। खड्गप्रभानि करविस्फुरनस्तथोऽग्रे शूलाग्रकान्तिनिविहेन दृशोऽसुराणां। यन्नागतं विलयमं सुगदीन्दुखण्ड योग्याननं तव विलोकयतं तदेतत्। दुर्वृत्तवृत्तशमनं तव देवि शीलं रूपं तथैतदविचिन्त्यमतुल्यमन्ये। वीर्या चाहं त्रिहृतदेव पराक्रमाणं वैरिक्वपि प्रकटितैव दया त्वयेत्थं। केनोपमा भवतु तेस्य पराक्रमस्य रूपं च शत्रुभयकार्यतिहारि कुत्र। चित्ते कृपा समरनिष्ठुरता च दृष्ट्वा त्वयेव देवि वरदे भुवने त्रयेऽपि त्रैलोक्यमेतदखिलं रिपुनाशनेन त्रातं त्वया समरमूर्धनि तेऽपि हत्वा नीता दिवं रिपुगणा भयमाप्यपास्तमस्माकमून्मदसुरारिभवं नमस्ते। शूलेन पाहि नो देवी पाहि खड्गेन चाम्बिके घण्टास्वनेन न पाहि चापजन स्वनेन च प्राच्यं रक्ष प्रतीक्षं च चण्डिके रक्ष दक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरसं तथेश्वरी। सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि चात्यर्थघोराणि ते रक्षास्मंस्तथा भुवम्। खड्गशूलगदादीनि यानि चास्त्राणि तेऽम्बिके करपल्लवसङ्गनी ते रस्मान् रक्ष सर्वतः। ऋषि उवाच एवं अस्तुतासुरे दिव्ये कुसुमैर्नन्दोद्भवे अर्चिता जगतं धात्री तथा गन्धानुलेपने भक्त्या समस्तस्त्रिदशदिव्यधूपैस्तु प्राह प्रसादसुमुखी समस्तान् प्रन्तान् सुरान्। दिव्युवाच व्रीतं त्रिदशा सर्वे यदस्मतो विवाञ्छितं देवावुचु भगवत्या कृतं सर्वं न किञ्चिद्वशिष्यते यद्यं निहतशत्रुरस्माकं महिषासुर। यदि चापवरो देयस् या अस्माकं महेश्वरी संस्मृता संस्मृता त्वं नो हिंसेथा परमापद। यश्च मर्त्यस्ते वैर विस्तङ्गस्तोषमलानने तस्य वितर्थ विभुवैर्धन्दारादिसम्पदं वृद्धायस्म प्रसन्ना त्वं भवेत सर्वदाम्बिके। ऋषि उवाच इति प्रसादिता देवै जगत्तोर्थे तथात्मनः तथेत्युक्त्वा भद्रकाली बभुवान्ति हृता नृप इत्येतत् कथितं भूप सम्भुता सा तथा पुरा। देवी देवशरीरेभ्यो जगत्त्रहितैषिणी पुनश्च गौरी देहात् सा समुद्भूता यथा भवत्। बधाय दुष्टदैत्यानां तथा शुम्भनिशुम्भयो रक्षणाय च लोकानां देवानाम् उपकारिणी। तच्छ्रीमुख्यमया ख्यातं यथावत् कथयामि ते। ई दुर्गा सप्तशती के 4 अध्याय छी। जखन महिषासुर के वध भऽ गेलै तखन सब देवता मिलकऽ माँ के स्तुति केलखिन। तऽ ई कम से कम ई अध्याय जे पूरा करै छी बहुत बढ़िआँ, बहुत गोटा तऽ पूरा पाठ करै छी, अगर जे नहि करै छी तऽ ई 4 अध्याय विशेष रूपसँ करी से आग्रह हम अहाँ सबके सुनेलहुँ। अगर जिनका नहि आबैए तऽ सीख सकै छी, हमर ई वीडियोके सङ्ग सङ्ग अहाँ सब सीख सकै छी, लेकिन गलती सलती माफ करब, हम कोनो पंडित पुरोहित नहि छी। हमरा जहिना आबैए भगवानके जहिना भजन कयल होइए, जहिना ग्रन्थ पढ़ल होइए ओहिना पढ़ी, हमर ई माननाइ अछि तऽ हम पढ़ै छी। तैँ गलती हम बहुत केने हैब तऽ गलती सलती माफ करब। सब गोटाके दुर्गा पूजाके बहुत बहुत शुभकामना। फेर मिलै छी दोसर वीडियोके सङ्ग, ताबत तक लेल जय माँ भवानी, जय सियाराम, जय मिथिला धाम।